प्रैक्टिस सेशन थ्री प्रथमा विभक्तौ आकारांत स्त्रीलिंग शब्दाः शिला शब्दः मरीचिका शब्दः इत्यादि शब्दाः शिला शिले शिलाः मरीचिका मरीचिके मरीचिकाः बालिका बालिके बालिकाः शाखा शाखे शाखाः गायिका गायिके गायिकाः वृद्धा वृद्धे वृद्धाः छाया छाये छायाः खंजा खंजे खंजाः अन्यवचनानि वदतु। पुष्पमाला पुष्पमालाः शाखा शाके छाये छायाः मक्षिका मक्षिके अजा अजाः शाखे शाखाः सर्वनामसहित अन्यवचनानि वदतु। इयं शिला इमे शिले इमाः शिलाः एषा मरीचिका एते मरीचिके एताः मरीचिकाः इयं पुष्पमाला इमे पुष्पमाले इमाः पुष्पमालाः इयं छाया इमे छाये इमाः छायाः इयं शाखा इमे शाखे इमाः शाखाः इयं शाखा इमे शाखे इमाः शाखाः इयं मक्षिका इमे मक्षिके इमाः मक्षिकाः इयं अजा इमे अजे इमाः अजाः एषा एते एताः एषा पुष्पमाला एते पुष्पमाले एताः पुष्पमालाः एषा छाया एते छाये एताः छायाः एषा शाखा एते शाखे एताः शाखाः एषा शाखा एते शाखे एताः शाखाः एषा मक्षिका एते मक्षिके एताः मक्षिकाः एषा अजा एते अजे एताः अजाः इमे पुष्पमाले एते पुष्पमाले इयं छाया एषा छाया इयं शाखा एषा शाखा इमाः शाखाः एताः शाखाः इमाः मक्षिकाः एताः मक्षिकाः इमे अजे एते अजे सह तौ ते सा ते ता अकाराकारान्त शब्दाः सः रामः सा छाया तौ द्राक्षागुच्छौ सः वरः
अजे ताह मरीचिकाः सह पत्रवाह ताह शिलाः ते दंताः ताह मक्षिकाः तौ कुक्कुटौ ते दीपाः कोऽपि दोषः अस्ति चेत् परिष्कारं कृत्वा वदतु। कुब्जा वा? आम् कुब्जा। गायकाः वा? न गायकः। वृद्धा वा? आम् वृद्धा। शाकाः वा? न शाखा। शरावः वा? न शरावाः। शरावौ वा? न चषकौ। कुब्जा, गायकः, वृद्धा, शाखा, शरावाः, चषकौ। मरीचिका वा? न मरीचिकाः। शाकाः वा? आम् शाकाः। वृद्धा वा? न वृद्धः। कृषिकः वा? आम् कृषिकः। खगः वा? न खगाः। बाणाः वा? आम् बाणाः। मरीचिकाः, शाकाः, वृद्धः, कृषिकः, खगाः, बाणाः।